ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यम् तं तोटकं वार्तिककारमन्यानस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपार करुणा सिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारम् प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। मौनो व्याख्या प्रकटितः परब्रह्मतत्त्वं युवानम् वर्षिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। मौनं व्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् वर्षिष्ठान्ते वसदृशि गणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् करकलितचिन्मुद्रमानन्दरूपम् स्वात्मारामं रामं मुदितवदनं मुदितवदनं दक्षिणामूर्ते। दक्षिणामूर्तिमीडे।
वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षन्नमामि वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारमारात् भुवनगुरुमीशं त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं दक्षिणामूर्तिदेवं जननमरणदुःख जननमरणदुःखच्छेददक्षं छेददक्षं नमामि। नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तुच्छिन्न संशयाः चित्रं वटतरोर्मूले वृद्धा शिष्यगुरुर्युवा गुरोस्तु गुरोस्तु मौनं मौनं व्याख्यानं व्याख्यानं शिष्यास्तु छिन्न संशयः शयाः निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः निधये सर्वविद्यानां विषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया भगिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये प्रबोधसमये स्वात्मानमेव वयं तस्मै श्रीगुरुमूर्तये नमः इदं दक्षिणामूर्तये। निचान्तर्गतम् इदं विश्वं दर्पणदृश्यमाननगरी तुल्यम् बहिः उद्भूतम् इव पश्यति मायया
निजान्तर्गतम् आत्मनि सच्चिदानंद आत्मनि ब्रह्मात्मनि ब्रह्मात्मनि निजान्तर्गतम् इदं दर्पण दृश्यमान नगरी तुल्यम् मायया बहिः उद्भूतम् इव पश्यति यथा निद्रया स्वप्नावस्थायां यः पश्यति यः सः प्रबोधसमये यः पश्यति यः सः साक्षात् कुरुते प्रबोधसमये साक्षात् कुरुते साक्षात् आत्मसाक्षात्कारः साक्षात् कुरुते यः साक्षात् कुरुते प्रबोधसमये स्वात्मानम् एव अद्वयं ब्रह्म सत्यम् इदं जगत् मिथ्या इति यः साक्षात् कुरुते तस्मै गुरुमूर्तये सः एव गुरुस्वरूपः गुरुमूर्तिः तस्मै गुरुमूर्तये इदं नमः नमस्कारः। अस्य श्लोकस्य विवरणं विस्तृतया अस्माभिः दृष्टम् इदानीं तत्त्वसुधा नाम अस्यां टीकायाम् अस्य टीकायाम् अस्य श्लोकस्य विवरणम् अति विस्तारेण टीकाकारेण उक्तमस्ति। यः इति उत्तरत्र सम्बन्धः इति वाक्यपर्यन्तं गतवर्गे अस्माभिः दृष्टम्। अद्य अन्तर्विद्यमानस्य इति आरभ्य पठनीयम्। इदानीं पठामः। अन्तर्विद्यमानस्य जगतः बाह्यत्वेन अनुभवे दृष्टान्तम् आह यथा निद्रया इति दृष्टान्तम् आह यथा निद्रया इति यथा निद्रया स्वाप्नं जगत् साक्षिणी स्वस्मिन् अध्यस्ततया स्थितमपि स्वस्माद् बहिः स्थितम् इव अनुभवति तद्वत् एव इदं जगत् प्रपञ्चम् अपि स्वस्मिन् प्रत्यक्चैतन्ये अध्यस्ततया स्थितम् एव स्व अध्यस्तदेहादितादात्म्य अध्यासवशात् तादात्म्य अध्यासवशात् स्वस्माद् बहिः इव पश्यति
स्वस्माद् बहिः इव इव पश्यति पश्यति अन्यथा अन्यथा जडस्य जगतः जडस्य जगतः प्रत्यक्चैतन्येन सह प्रत्यक्चैतन्येन सह संयोगादि संयोगादि अन्यतम संबंध अन्यतम संबंध असंभवेन असंभवेन प्रतीचः प्रतीचः सकाशात् सकाशात् जगद्भानं न स्यात् जगद्भानं न स्यात् तस्मात् तत्र तस्मात् तत्र अध्यस्थम् एव तत् अध्यस्तम् एव तत् अंतर विद्यमानस्य जगतः इदं जगत् दृश्यमानम् इदं जगत् कुत्र अस्ति अन्तः निजान्तर्गतम् आत्मनि निजान्तर्गतम् पश्यन् आत्मनि निजान्तर्गतम् निद्राकाले अंतर्विद्यमानस्य जगतः भाग्यत्वेन अनुभवे दृष्टान्तम् आह यथा निद्रया इति जगत् इदं जगत् कुत्र अस्ति निजान्तर्गतम् अंतर्विद्यमानम् इदं जगत् किन्तु अस्माकम् अनुभवः भाग्यत्वेन अस्ति तदर्थं दृष्टान्तम् आह यथा निद्रया स्वप्नावस्थायां यथा स्वप्न प्रपञ्चः स्वस्मिन्नेव भवति स्वस्मिन् एव अनुभवः स्वस्मिन् एव स्वप्नावस्थायां स्वप्नजगतः अनुभवः भवति निद्राकाले अस्माकं मनसि एव स्वप्नजगति पर्वताः दृश्यन्ते नद्यः दृश्यन्ते नगराणि सर्वाणि स्वप्न अवस्थायां स्वप्नजगति दृश्यन्ते तत् आत्मनि अध्यस्तम् अस्ति तत् साक्षिणि आत्मनि अध्यस्तम् अस्ति तथापि निद्रावशात् वयम् अहं स्वप्नं पश्यामि इति न अनुभवामः स्वप्नावस्थायाम् अहं स्वप्नं पश्यामि इति अनुभवः अस्ति वा नास्ति स्वप्नावस्थायां यत् जगत् दृश्यते तत् जगत् सत्यवत् भाति तत् जगत् स्वप्नजगत् इति वयं न पश्यामः जगद्वत् तत् भाति अतः पर्वतः मम भगिः अस्ति नद्यः मम भगिः अस्ति इति अस्माकम् अनुभवः वयम् अनुभवामः यथा स्वप्नस्य आधारः
आधारः अन्तः अन्तः अस्ति, किन्तु बहिः प्रतीतिः बहिः अस्ति। तथा एव जाग्रत अवस्थायाम् इदं जगत् यत् इदं जगत् प्रतीयते कुत्र प्रत्यक्चैतन्ये। स्वप्नावस्थायाम् इदं स्वप्नजगत् बहिः प्रतीतिः यथा भवति तथा जागृत अवस्थायाम् अपि इदं जगत् प्रत्यक्चैतन्ये अध्यस्तम् अस्ति। यथा निद्रया स्वाप्नं जगत् साक्षिणी स्वस्मिन् अध्यस्ततया स्थितमपि स्वस्मात् बहिः स्थितम् इति अनुभवति। तद्वत् निद्रावस्थायां यत् जगत् वर्तते तज्जगत् कीदृशं जगत्? स्वाप्नं जगत्। जगत् कुत्र अस्ति? साक्षिणी एव, स्वस्मिन् एव, स्वस्मिन् एव अध्यस्तं भवति। इत्युक्ते अन्तः एव अस्ति, स्वस्मिन् साक्षिणी अध्यस्ततया स्थितं भवति स्वाप्नं जगति। किन्तु स्वस्मात् बहिः स्थितम् इति यथा अस्माकम् अनुभवः, तद्वत् जाग्रत अवस्थायामपि तद्वत् एव इदं जगत् प्रपञ्चः अपि स्वस्मिन् प्रत्यक्चैतन्ये अध्यस्ततया स्थितं भवति। अत्र प्रश्नः उदेति, तर्हि बहिः कुतः भासते? बहिः कुतः भासते इति पृच्छेत् तस्य उत्तरं देहादि तादात्म्य अध्यासवशात् प्रत्यक्चैतन्ये अध्यस्ततया स्थितं भवति इदं जगत्। स्वात्मनि अध्यस्तः इदं जगत्। स्वाध्यस्थ स्वस्मिन् अध्यस्थ देहादि तादात्म्य अध्यासवशात् जगत् वास्तविकतया बहिः नास्ति, किन्तु देहादि तादात्म्य अध्यासवशात् वयं मन्यामहे यत् अयं देहः एव अहम् इति। यदा वयं देहेन सह तादात्म्यं कुर्मः, अहं देहः, अयं देहः एव अहम्, अहं देहः इति देहेन सह तादात्म्यं भवति। यदा वयं कुर्मः तादात्म्यं, तदा देहात् बहिः यत्किमपि भवतु तत् भाग्यम् इति प्रतीयते। यत्किमपि वस्तु देहात् बहिः, यत्किमपि वस्तु देहात् बहिः भवति तत् भाग्यम्। किमर्थं भाग्यम् इति प्रतीतिः भवति? अहम् एषः देहः, अयं देहः अहम्, अतः देहात् बहिः परिच्छिन्नत्वात् अहं देहेन परिच्छिन्नवान् भवति। अहं सच्चित् आनन्द आत्मा इति ज्ञानं नास्ति, मम एतत् ज्ञानं नास्ति, किन्तु अहं देहवान् परिच्छिन्न देहवान् इति ज्ञानम् इति अज्ञानमेव अस्ति। अतः किमर्थं देहवान् इति तादात्म्यं, तादात्म्येन अध्यास, अतस्मिन् तद्बुद्धिः, अतस्मिन् तद्बुद्धिः, आत्मनि
देहबुद्धिः तदर्थम् एव परिच्छिन्नत्वबुद्धिः अहं देहवान् इति तदेव तादात्म्यम् अध्यासवशात् तादात्म्य अध्यासवशात् अहं देहवान् इति बुद्धिः अस्ति अतः देहात् बहिः इति प्रतीतिः भवति इदं जगत् कुत्र अस्ति अतः देहात् बहिः इदं जगत् देहात् बहिः अस्ति यथा स्वप्नावस्थायां तस्मिन् अध्यस्ततया इदं जगत् यद्यपि स्थितं किन्तु बहिः स्थितम् इति यथा अनुभवः भवति तद्वत् जाग्रतावस्थायामपि जाग्रतावस्थायां प्रत्यक् चैतन्ये आत्मनि इदं जगत् अध्यस्ततया भवति किन्तु देहादितादात्म्य अध्यासवशात् स्वस्मात् बहिः इव पश्यति स्वस्मात् बहिः इव स्वस्मात् बहिः इव अतः प्रत्यक् चैतन्ये इत्युक्ते प्रत्यक् तत् प्रत्यक् तत् चैतन्यं प्रत्यक् चैतन्यम् अंतरात्मनः इत्यर्थः प्रत्यक् चैतन्यम् अंतरात्मनि जागृत प्रपंचम् जागृत अवस्थायाः प्रपंचः अथवा जागृत अवस्थायां यत् यः प्रपंचः दृश्यते तत् प्रत्यक् चैतन्ये अध्यस्तः प्रत्यक् चैतन्ये अध्यस्तं कृतं तादात्म्य अध्यासवशात् तादात्म्यस्य अध्यासः तादात्म्य अध्यासः देह आदिपदात् इंद्रियाणि मनः बुद्धिः देह संबंधीनि यानि वर्तन्ते सर्वाणि देहः आदिः इति देहादिः देहादि तादात्म्य अध्यासवशात् स्वस्मात् बहिः तस्मात् बहिः प्रत्यक् चैतन्ये अध्यस्ततया प्रत्यक् चैतन्ये आरोपितम् इदं जगत् सुपरिम्पोज्ड ऑन प्रत्यक् चैतन्य साक्षिणी साक्षी चैतन्ये प्रत्यगात्मनि प्रतीचि तादात्म्यम् इत्युक्ते आइडेंटिफिकेशन एकीभावः अहम् इति नो differentiation between anatma and atma अनात्मनि आत्मबुद्धिः अतस्मिन् तद्बुद्धिः अध्यासः तादात्म्य आइडेंटिफिकेशन तादात्म्य अध्यासवशात् अज्ञानेन तादात्म्य अध्यासवशात् देहादि तादात्म्य अध्यासवशात् स्वस्मात् बहिः इव इत्युक्ते मिथ्या जगत् स्वस्मात् बहिः नास्ति किन्तु स्वात्मनि एव प्रत्यगात्मनि एव प्रतीचि एव अस्ति निजान्तर्गतम् इदं विश्वं दर्पण दृश्यमान नगरी तुल्यम् जगत् कुत्र अस्ति भाग्यं जगत् नास्ति तज्जगत्तु वास्तविकतया कुत्र अस्ति आत्मनि एव तादात्म्य अध्यासवशात् बहिः स्थितम् इव भाति स्वप्नवत् यथा निद्रया अन्ते आचार्यः वदति अत्र टीकाकारः वदति इदं जगत् तु जडम् एव इदं जगत् जडं वा चेतनं वा जडम् आत्मा चेतनः अत्र प्रश्नः भवति कः प्रश्नः जडचेतनयोः कः सम्बन्धः जगत् जडम् इनर्ट
आत्मा चेतना आत्मा चेतनः जडस्य जगतः प्रत्यक् चैतन्येन सह संयोगः संयोगः इत्युक्ते सम्बन्धः जगत् जडं भवति आत्मा चेतनः जडचेतनयोः मध्ये कः सम्बन्धः भवति सम्बन्धः भवितुम् अर्हति वा शक्नोति वा संयोगसम्बन्धः संयोगः सम्बन्धः न सम्भवति किमर्थं न सम्भवति आत्मा असङ्गः निर्विकारः निरवयवः आत्मनः अवयवत्वं नास्ति यत्तदृशम् अग्राह्यम् अगोत्रम् अचक्षुश्रोत्रं ददपाणिपादं नित्यं विभुं सर्वगतं सुसूक्ष्मं यद्भूतयोनि परिपश्यन्ति धीराः आत्मनः पाणिः नास्ति पादः नास्ति चक्षुः नास्ति श्रोत्रं नास्ति अतः आत्मनः अवयवाः न सन्ति निरवयवः आत्मा यदि आत्मा निरवयवः निरवयव आत्मना सह जडस्य जगतः सम्बन्धः कथं सम्भवति संयोगसम्बन्धः न सम्भवति these two things one is inert other one is chetana two things can exist separately यथा पुस्तकम् अस्ति कुत्र अस्ति उत्पीठिकायाम् उपरि a book is on the table उत्पीठिकायाम् उपरि पुस्तकम् अस्ति तत्र पुस्तक उत्पीठिकयोः संयोगसम्बन्धः पुस्तक is in contact book is in contact with the table utpitika sanyoga sambandha the location of the book on the table and the contact sanyoga sambandha संयोग संबंधः अत्र आत्मनि विषये न सम्भवति प्रत्यक् चैतन्येन सह जडस्य जगतः सम्बन्धः संयोग सम्बन्धः न सम्भवति समवाय सम्बन्धः सम्भवति वा all these are the language of nyaya संयोग सम्बन्धः a book on the table contact between the book and the table it has surface contact only is there to the size of the book whatever the size of the book that surface the bottom surface that is in contact with the table that is sanyoga sambandha example samavaya sambandha is concept in the nyaya vaisheshika darshana it is translated as inherence inseparable relation inseparable relation is samavaya sambandha a relationship between two things that cannot be separated without one of them being destroyed that is samavaya sambandha nitya sambandha samavayah samavaya sambandha is nitya sambandha it exists between two things which are inseparable ayuta siddha technically called ayuta such a ayuta siddha vrittihi ayuta siddha ityukte two entities where one cannot exist without the other udaharanam
whiteness of a cloth. Shveta varna vastram asti. Whiteness, the shveta, that shveta, the color, the shveta varna cannot exist without a white, without the cloth. अतः कः सम्बन्धः श्वेत वर्ण वस्त्र तथा वस्त्रस्य वस्त्रयोः श्वेत वर्ण वस्त्र श्वेतवर्ण वस्त्रयोः कः सम्बन्धः समवाय सम्बन्धः अयुत सिद्ध वृत्तिः inseparable relation नित्य संबंधः समवाय संबंधः the whiteness, the white color, whiteness and the cloth, they are inseparable. अतः संबंधः द्विविधं भवति संयोग संबंधः समवाय संबंधः संयोग संबंधः न संभवति जगत् जडम् आत्मा चेतनः चित् जड जड चिद् चितोः चित् जडो जड चित् जडयोः संबंधः संयोग संबंधः न संभवति समवाय संबंधः तदपि न संभवति there is no inseparable relation between jada jagat and chetana because this jagat is drishyamana nagari darpanam darpana drishyamana nagari tulyam. There is no eternal or permanent connection between this jada jagat and chaitanyam. तर्हि कीदृशः सम्बन्धः अस्ति चित् जडयोः चित् जड ग्रन्थि that सम्बन्ध वयं वेदान्तिनः वेदान्ते वदति अधिष्ठान अध्यास सम्बन्धः इत्युक्ते सत्यमिथ्या सम्बन्धः संयोग सम्बन्धः न सम्भवति समवाय सम्बन्धः अपि न सम्भवति समवाय सम्बन्धः अन्य उदाहरणमपि अस्ति यथा पाटलम् अथवा जपाकुसुमं रक्तवर्ण जपाकुसुमं red hibiscus flower the redness the color and the flower they cannot be separated samavaya sambandha one cannot exist without the other the sambandha the relation is permanent ayuta siddhi is it like here no that is also not possible because atma niravayavaha केनापि सह कस्यापि सम्बन्धः न संभवति not possible no सम्बन्धः possible तर्हि कीदृशः सम्बन्धः आत्मा अनात्मनोः इदं जगत् अनात्मा आत्मा चेतनः आत्मा अनात्मनोः कः सम्बन्धः सत्यमिथ्या सम्बन्धः अधिष्ठान अध्यास सम्बन्धः इदं जगत् आत्मनि अध्यस्तं भवति यदि आत्मनि अध्यस्तं न स्यात् यदि इदं जगत् आत्मनि अध्यस्तं न स्यात् तर्हि जगतः भानं कदापि न अभविष्यत् तदेव अत्र टीका कारण उक्तम् प्रतीचः सकाशात् जगद्भानं न स्यात् संयोगादि अन्यतम संबंध अभावेन अन्यतम असंभवेन संयोगादि अन्यतम संबंध असंभवेन if there is not no sambandha connection other than sanyoga etc sanyoga sambandha samavaya sambandha other sambandha if it is not that other sambandha is
सत्यमिथ्या सम्बन्धः। यदि सत्यमिथ्या सम्बन्धः नास्ति तर्हि इदं जगत् भानं, जगतः भानं, the appearance of the jagat is not possible if there is no adhisthana adhyasa sambandha, that is satyamitya sambandha. Idam jagatah bhanam na sambhavati. Jagat bhati na to swayam bhati. Satyavat idam jagat bhati, mitya jagat bhati, satya atma asti, atmani idam jagat adhyastam bhavati, atah jagat bhati. अतः जगतः सत्ता, जगतः सत्त्वम् आत्मनः तदेव सत्यमित्या सम्बन्धः। यदि इदं जगत् न आत्मनि अध्यस्तं तर्हि इदं जगतः भानं कथं सम्भवति? न स्यात्। तस्मात् therefore conclusion तत्र अध्यस्तम् एव तत् इदं जगत् Adhyastam eva, it is superimposed on the Atma. Therefore, the Jagat appears. Therefore, it appears. Darpana drishya nagara, drishyamana nagari, tulyam, idam vishvam. Ataha siddham bhavati, yat Jagat Atmani kalpitam eva asti. Atmani kalpitam idam Jagat bhati. Swataha na bhati. स्वतः न भाति आत्मनि कल्पितम निजांतर्गतम इदम आत्मनि निजांतर्गतम इदम जगत आत्मनि कल्पितम इदम जगत भाति यथा स्वप्नः यथा स्वप्नः स्वप्नपुरुषः यथा स्वप्न प्रपंचः प्रबुद्धस्य कृते मिथ्या भवति तथा एव ज्ञानिनः कृते इदं जगत् मिथ्या भवति आत्मनि कल्पितः भवति प्रतिबिम्बमात्रं भवति। एतदेव अर्थः अस्य अनुच्छेदस्य। यथा पुरुषः स्वप्नात् प्रबुद्धः भवति स्वप्नप्रपञ्चस्य किं भवति स्वप्नः मिथ्या वास्तविकतया नास्ति इति यथा ज्ञानं स्वप्नः मिथ्या इति ज्ञानं यथा भवति प्रबुद्धस्य पुरुषस्य मनुष्यस्य तथा एव ज्ञानं प्राप्य ज्ञानिनः कृते इदं जगत् आत्मनि कल्पितम् इदं जगत् प्रतिबिंब मात्रम भवति जस्ट अ रिफ्लेक्शन नॉट रियल अतः एव ब्रह्म सत्यम जगत मिथ्या। So it is because of the delusion due to the superimposition of tadatmya adhyasa with the body and the other which are superimposed on the atma. Therefore, this Jagat Bhati. Otherwise, if the Jagat is not superimposed on Atma, then this insentient Jada will not appear because no other sambandha is possible other than the Adhisthana Adhyasa sambandha, Satyamitya sambandha. Since no other sambandha is not possible, without that Satyamitya sambandha, Jagat Bhanam is not possible. Therefore, it is very clear this Jagat is superimposed on the Atma. So, for that only this Drishtanta, Swapna Drishtanta is given. Swapna Drishtanta in Swapna, what happens? For the person in the Swapna, he sees mountains, he sees rivers, etc. For them it is real. But after he wakes up, in the Swapna Prapancha, it looks real and it is external to the dreamer. But after he wakes up,
What happened to that? That external world in the Swapna is no more available. Therefore, what is external? That is Mithya. Yatha Mithya Tadvat Jagratavasthayam api. Similarly, because in the Swapna we have false identification with the Swapna Prapancha, and therefore Swapna appears. For the dreamer, the Swapna Jagat appears. Bhagihi, the same way in the Jagratavasa also. In the Chaitanyam, what is inside, what is outside? There is no inside, there is no outside. So, no connection is also possible between these two. If at all connection, not if at all. The connection is there, that connection is Adhisthana Adhyasa Sambandha, Satyamitya Sambandha. So, this Jagat is an appearance on Chaitanyam. Its appearance on consciousness. So, since Sanyoga Sambandha is not possible because Atma doesn't have any parts, partless, nothing can touch Atma, and Samavaya Sambandha also not possible. Therefore, only Sambandha which is possible is this Adhyasa, Adhyastha, superimposition. Therefore, this world is, Jagat is an appearance on Chaitanyam. Tasmat adhyastam eva tat ityukte kim tat jagat. Ataha idam jagat adhyastam eva iti uktam. Anantaram टीकाकारः उपनिषदः वाक्यानि अपि वदति. पठामः. तथा च प्रत्यगात्मानं प्रकृत्य श्रुतिः भवति. पुरत्रये क्रीडति यश्च जीवः पुरत्रये क्रीडति यस्य जीवः ततस्तु जातं सकलं विचित्रम्. ततस्तु जातं सकलं विचित्रम्. आधारमानन्दखण्डबोधम् लयं याति यस्मिन् लयं याति पुरत्रयं च. यस्मिन् लयं याति पुरत्रयं च. कुत्र अस्ति एषः मन्त्रः? कैवल्योपनिषदि. Acharya quotes from different Upanishads. Kaivalya Upanishad. Dvitiya mantraha. Etasma jayate pranaha. एतस्मात् जायते प्राणः. Etadapi. Manas sarvendriyani cha. मनः सर्वेन्द्रियाणि च. Tam vagyurjyotirapaha. कं वायुर्ज्योतिरापः Prathivi vishvasya dharini. पृथ्वी विश्वस्य धारिणी. एषः मन्त्र कैवल्योपनिषदि अपि अस्ति, मुण्डकोपनिषदि अपि अस्ति. मय्येव सकलं जातं. मय्येव सकलं जातं. मयि सर्वं प्रतिष्ठितं. मयि सर्वं प्रतिष्ठितं. मयि सर्वं लयं याति. मयि सर्वं लयं याति. तत् ब्रह्माद्वयमस्म्यहम्. तत् ब्रह्माद्वयम् अस्म्यहम्. इति यथा स्वप्नप्रपञ्चोऽयम्. यथा स्वप्नप्रपञ्चोऽयम्. मयि माया विजृम्भितः. मयि माया विजृम्भितः. एवं जगत्प्रपञ्चश्च. एवं जगत्प्रपञ्चश्च. प्रपञ्चश्च not seen clearly. मयि माया विजृम्भितः.
मयि मयि माया माया विजृम्भितः विजृम्भितः इति पुराणवचनं च। इति इति पुराणवचनं पुराणवचनं च। च। ततः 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 प्रतीच्येव प्रतीच्येव जाग्रत्प्रपञ्चः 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 अध्यस्तः अध्यस्तः अनुभूयते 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 भ्रान्त्या बहिः इव बहिः इव भ्रान्त्या बहिः इव भ्रान्त्या बहिः इव इति भावः। इति भावः। पुरत्रये क्रीडति यश्च जीवः अस्य अस्य श्लोकस्य अर्थः कः कैवल्य उपनिषदि वर्तते। अत्र आचार्यः कथ्यते यत् जीवः पुरत्रयमस्ति। पुरत्रयम् इत्युक्ते तिस्रः अवस्थाः एव, जागृत स्वप्न सुषुप्ति अवस्थासु अथवा स्थूल सूक्ष्म शरीर कारण शरीरेषु पुरत्रये जागृत स्वप्न सुषुप्ति अवस्थासु क्रीडति अथवा स्थूल सूक्ष्म कारण शरीरेषु क्रीडति। प्लेइंग जीवः। कः जीवः? यश्च जीवः, यः जीवः पुरत्रये क्रीडति सः ततः तु सः स्वस्वरूपात् पृथक् नास्ति। जाग्रत स्वप्न सुषुप्ति रूपाः अवस्थाः पुरत्रयः। तत्र जीवः क्रीडति। सः जीवः परमात्मा। सः परमात्मा एव। आधारम् आनंद अखंडबोधम्। सः जीवः परमात्मा एव समस्तस्य जगतः आधारः भवति। सः अखंडं खंडरहितः बोधमिति बोधस्वरूपः। यस्मिन् लयं याति पुरत्रयं च। तस्मिन् जीवे एव, आत्मनि एव, तस्मिन् जीवे एव लयं याति इदं पुरत्रयम्। जीवः पुरत्रये क्रीडन्ति। यस्मिन् जीवे एव इदं पुरत्रयं याति, लयं याति। यथा समुद्रे तरंगाः जायन्ते, वेव्स कुत्र लीयन्ते? तत्रैव समुद्रे एव लीयन्ते। तथा एव इदं जातं सकलं विचित्रं जगत्, तस्य इदं सकलम् इदं जगत् याति कुत्र? यस्मिन् इति, यस्मिन् लये इदं जगत् यस्मिन् परमात्मनि एव उत्पद्यते तस्मिन् एव लयं गच्छति। जीवः परमात्मनः न भिन्नः। अतः सः जीवः परमात्मा पुरत्रये क्रीडति। तस्मादेव इदं सकलं विचित्रं जगत् जातं। सः परमात्मा इदं जगतः, अस्य जगतः आधारः। सः परमात्मा आनन्दः, आनन्दस्वरूपः, खण्डरहितः बोधस्वरूपः। तस्मिन् परमात्मनि एव इदं पुरत्रयं लयं याति। It goes back, merges in the same Paramatma. अतः जीवस्वरूपं जीवः
जीवस्य स्वरूपं जीवः आत्मा एव। जीवः जीवात्मा, तथैव जीवात्मा इति उच्यते। जीवः आत्मा। जीव परमात्मनोः कः भेदः? आत्मदृष्ट्या भेदः नास्ति, अतः जीवः एव परमात्मा। तदर्थमेव गीतायामपि भगवता उक्तं मत्तः न अन्यत्, मत्तः न अन्यत्। अनन्तरं द्वितीय मन्त्रः एतस्मात् जायते। एषः श्लोकः मुण्डक उपनिषदि अपि वर्तते। एतेन अत्र स्पष्टीभवति इदं भौतिकं जगत् पञ्चभूतात्मकम् इदं जगत्। कं वायुः, कम् इत्युक्ते आकाशः, वायुः ज्योतिः आपः पृथिवी, तथा च इदं जगत् आध्यात्मिक जगत्, प्राणः मनः इन्द्रियाणि सर्वं एतस्मात् परमात्मनः जायते इति अत्रैव उक्तं, परमात्मनः उद्भूतम्। अतः सर्वकारणत्वं ब्रह्म, तस्मात् ब्रह्मणः एव सर्वाणि जातानि। अतः जगत् कारणं ब्रह्म। का इदं जगत् कार्यं जगत् कारणात् ब्रह्मणः न पृथक्। कारणात् ब्रह्मणः पृथक् न नास्ति इदं जगत्। इदं जगत् यत् इदं जगत् कार्यत्वेन दृश्यते तत् कारणात् ब्रह्मणः न भिन्नम्। अतः एव उक्तं मय्येव सकलं जातं। यदा जीवस्य ज्ञानं भवति अहम् आत्मा ब्रह्म इति, तत्र सः जीवः एव वदति मय्येव सकलं जातम्। अत्र मयि इत्युक्ते अस्मत् शब्दस्य सप्तमी विभक्तिः। अहम् इत्युक्ते किं? न तु देहः। अहं शब्देन देहः न विवक्षितः, किन्तु साक्षी चैतन्यम् आत्मा ब्रह्मात्मा। यदा ज्ञानमुदेति तदा ज्ञानी वदति मयि ब्रह्मणि एव सकलं जातम् इदं विश्वं जातं जायते। मयि एव इदं जगत् सर्वम् इदं जगत् प्रतिष्ठितं भवति, तिष्ठति। मयि एव इदं जगत् लयं याति, विलीयते इदं जगत्। अतः तत् ब्रह्म, अद्वयं ब्रह्म, अहम् अस्मि एव इति महावाक्यम्। अहं तत् ब्रह्म, अद्वयं ब्रह्म, अहमस्मि। अतः जीवब्रह्मणोः अभेदः जीवब्रह्मणोः अभेदं प्रतिपादयति एषः मन्त्रः। अतः एव पूर्वम् उक्तं जीवः पुरत्तरे क्रीडति, यस्मिन् सः एव आधारः अखण्डः बोधस्वरूपः, तस्मिन् एव लयं याति इति उपनिषत्सु वाक्येषु जीवब्रह्मणोः ऐक्यं दृश्यते। जीवः ब्रह्मणः न पृथक्, जीवब्रह्मणोः ऐक्यं, तद्ब्रह्म एव अस्य जगतः कारणं। कार्य जगत् कारणात् न भिन्नम्। अतः इदं जगतः इदं जगत् यत् प्रतीयते तस्य सत्त्वं नास्ति। तत् मिथ्या एव प्रतीयते कार्यत्वात्।
कार्यत्वात् कारणात् अभिन्नम् इदं जगत् कारणं तु ब्रह्म एव इदं जगत् अतः मिथ्या एव इति इदं जगत् यत् प्रतीयते तत् कार्यं जगत् अस्य जगतः कारणं किं ब्रह्म एव ब्रह्मणः न भिन्नः इदं जगत् जीव ब्रह्मणोः कः सम्बन्धः जीवः ब्रह्म एव ऐक्य सम्बन्धः ब्रह्म जगतोः कः सम्बन्धः सत्यमित्या सम्बन्धः यत् जगत् प्रतीयते तत् तस्य भातिः तस्य भानं जगतः भानं स्वतः न भवति तत्तु अध्यस्तम् इदं जगत् अध्यस्तम् एव आत्मनि अतः एव भाति अतः सत्यमित्या अधिष्ठान अध्यास संबंधः अस्ति ब्रह्म जगतोः अध्यास अधिष्ठान संबंधः सत्यमित्या संबंधः जीव ब्रह्मणोः ऐक्य संबंधः उक्त्वा अनन्तरं अस्य प्रपञ्चस्य मायामयत्वमपि अत्र दृष्टान्तेन सह उच्यते पुराणवचनं कस्मिंचित् पुराणे वर्तते एतत् यथा प्रपञ्चोऽयं स्वप्नकाले दृश्यमानं तदेव दक्षिणामूर्ति स्तोत्रे अपि प्रथमश्लोके उक्तं तदेव कस्मिंचित् पुराणे अपि अस्ति पुराणवचनं च स्वप्नकाले दृश्यमानं सर्वं वस्तुतः कुत्र अस्ति मनसि एव भवति मायावशात् बहिः भासते विजृम्भते यथा स्वप्न प्रपंचोऽयम् अयं प्रपंचः स्वप्न प्रपंचः मयि इत्युक्ते स्वप्न प्रपंचे स्वप्न द्रष्टरि विजृम्भितः भवति तथा एव जागृत प्रपंचः मयि ब्रह्मणि चैतन्ये आत्मनि विजृम्भितः माया विजृम्भितः इट इज अ प्रोजेक्शन ऑफ माया आत्मनि अतः जागृत प्रपंचः प्रत्येगात्मनि एव अध्यस्तः अस्ति किन्तु अविद्यावशात् बहिः इव प्रतिभाति यदा ज्ञानं भवति तदा दृश्यमानम् इदं सर्वं जगत् अखण्ड बोधस्वरूपे आत्मनि एव कल्पितम् अस्ति इति यदा ज्ञानं भवति तदा अनुभवति साधकः मुमुक्षुः अनुभवति अतः अस्य जगतः वास्तविकी सत्ता नास्ति केवलं भ्रान्त्या दृश्यते ततः उक्तं ततः प्रतीचि एव आत्मनि एव जागत् प्रपञ्चः अध्यस्तः जागृत प्रपञ्चः अनुभूयते मिथ्या जगत् अनुभूयते भ्रान्त्या ड्यू टू डेल्यूशन भ्रान्त्या बहिः इव एव इति भावः बहिरेव इति भावः बहिः इव इति भावः बहिः अस्ति इति भावः भ्रान्तिदृष्ट्या बहिः अस्ति इति इति मन्यते अज्ञानी मन्यते किन्तु कुत्र अस्ति आत्मनि एव कल्पितम् तदेव ज्ञानिनां दृष्टिः भवतु तत्पर्यन्तं the next paragraph we will see a beautiful discussion acharya nicely tikakara presents clearly
The first mantra needs tika. Still it has to go 2 more pages. After that, we will read the second mantra. So we will stop here. Nanu Swatmani, from there we have to start. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Dhanyavadaha. ಧನ್ಯವಾದ ಗುರುಜಿ. ಧನ್ಯವಾದರ್ಜಿ. I think you can follow simple Sanskritam. Tika also made it simple. When look difficult, it is not really. Reading again and again, Arthaspuranam will happen. ಬೆಸ್ಸಿ. ಧನ್ಯವಾದ. ಥ್ಯಾಂಕ್ ಯು. ಧನ್ಯವಾದ.